नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। अधुना मंत्राणां मानसरूपत्वम् अथवा मनोवृत्तिरूपत्वं तत्र गतकक्षायां विचारितम्। तथा च मनोमयपर्याये ऋगादीनां वेदानां दक्षिणपक्षत्वम् उत्तरपक्षत्वम् इत्येवं रूपेण मनोमयस्य अवयवत्वं तत्र श्रुतम्। वेदस्य मनोमयाङ्गत्वं कथं सम्पद्यते इति शङ्का कृता। तन्निवारणाय वस्तुतः यजुरेव शिरः इत्यत्र यजुःशब्दवाच्यः यः यजुर्वेदः स च वेदः कथं स्वीकर्तुं शक्यः इति आशङ्का कृता। कुतः वेदः तत्र वेदस्य मनोमयत्वं कथं? शब्दराशिर्वेदः शब्दरूपत्वं वर्तते, किन्तु मनोमयत्वं कथं तस्य? मनसः विकारत्वं कथं? यदि तदभावे अन्यत्र तु प्रायः इदानीम् अन्नमयकोशपर्याये प्राणमयकोशपर्याये च यानि अङ्गानि श्रुतानि शिरः पाण्यादीनि अङ्गानि श्रुतानि तानि तेषामेव अवयवभूतानि वर्तन्ते इति कृत्वा शिरः पाण्यादिमत्वं तेषां सम्भवति। अत्र तु तावत् ऋगादिवेदानाम् अक्षररूपत्वादेव हेतोः मनोमयस्य अङ्गत्वं कथं सम्पद्यते इति आशङ्का कृता। तदानीम् उक्तं तत्र स्थानप्रयत्ननादस्वरवर्णपदवाक्यविषया तत्सङ्कल्पात्मिका तद्भाविता च वृत्तिः श्रोत्रादिकरणद्वारा यजुःसङ्केतविशिष्टा यजुरित्युच्यते। तर्हि का यजुः इति चेत् यदा तत्र स्थानादिविशेषाः वर्तन्ते तत्र प्रयत्नविशेषात् स्थान नाम कण्ठ ताल्वादिषु स्थानेषु अभिहतः वायुः नादादि स्वरूपं प्राप्य ह्रस्वत्वादि धर्मं च प्राप्य वर्णो भूत्वा अभिव्यज्यते। ते एव वर्णाः अर्थवत्तया यदा गुंफिताः भवन्ति तदानीं पदमिति शब्दवाच्याः भवन्ति ते वर्णाः। तानि पदानि तत्र क्रमेण यदा नाम आकाङ्क्षासन्निधि इत्यादि रूपेण तत्र व्यवस्थितानि भवन्ति तदानीं वाक्यमित्युच्यते। इत्येवं रूपेण वाक्यरूपाः वर्तन्ते वेदाः। तथा च यद्यपि अक्षरसमवायत्वं वर्तते तथापि मनोमयत्वमपि तेषां वर्तते। नाम वस्तुतः मनोवृत्तिरूपाः एव ते। अनन्तरं किं भवति? तत्सङ्कल्पात्मिका तद्भाविता च वृत्तिः। तत्र
वेदानां वर्णपदवाक्येषु पूर्वोक्त नियताक्षरपादावसानत्वसङ्कल्परूपत्वं भवति। ततः परं तद्भाविता च वृत्ति। तद्भाविता नाम यजुर्वेदो अयम् इत्येवम् आकारोपेतः सः भवति इत्यतः इदं सर्वं मनोवृत्तिरूपमेव इत्यतः सा वृत्तिः श्रोत्रादिकरणद्वारा यजुस्सङ्केतविशिष्टा यजुरित्युच्यते। यदा तदेव शब्दरूपत्वम् आप्नोति अर्थात् मनोरूपेण मनोवृत्तिरूपेण विद्यमानाः एते सर्वेपि शब्दादयः यदा उच्चार्यन्ते तदानीम् इत्युक्ते श्रोत्रादिकरणद्वारा अभिव्यज्यन्ते तदानीं यजुः यजुर्वेदः इति कथ्यते। अर्थात् तेषां वस्तुतः स्वरूपं किं रूपमिति चेत् मनोमयत्वमेव तेषां स्वरूपम् अर्थात् मनोवृत्त्यात्मकत्वं तेषाम्। सा मनोवृत्तिः यदा अभिव्यज्यते शब्दादिभिः तदानीं स च शब्दविशेषः यजुःशब्देन कथ्यते। अतः मनोमयत्वं सम्भवति इत्युक्तम्। तदुपरि इदानीम् उच्यते एवञ्च ऋक् एवञ्च साम इति अतिदेशः कृतः। किमिति यथा यजुः तत् मनोमयात्मिका भवति मनोवृत्त्यात्मिका भवति तद्वत् ऋग्वेदोऽपि तथैव साम अपि तथैव। एवञ्च मनोवृत्तित्वे मन्त्राणां वृत्तिरेव आवर्त्यते इति मानसो जपः उपपद्यते। किमर्थं तत्र यजुरादीनां मनोमयत्वं स्वीकर्तव्यम् इति चेत् वेदे तावत् मानसः जपः उपदिष्टः वर्तते। जपो नाम कोऽर्थः भवति? जपः नाम पुनः पुनः तस्य आवर्तनं कर्तव्यं भवति। अत्र तु मानसः जपः उक्तः वेदविषयकः। मनोवृत्तिरूप एव भवति सः जपः। जपो नाम पौनःपुन्येन आवर्तनञ्च अत्र वेदस्य बाह्यविषयत्वे न सम्भवति। अर्थात् यथा घटपटादिरूपत्वे वेदस्य इदं न सम्भवति। किं न सम्भवति? आवृत्तिः न सम्भवति। तर्हि यदि आवृत्तिः स्यात् तर्हि अवश्यमेव आवृत्तिः मनसि क्रियते इति कृत्वा नाम मानसो जपः अयमिति कृत्वा मनोवृत्त्यात्मकत्वं तस्य स्यात्। तर्हि यदि मनोवृत्त्यात्मकत्वं यजुरादीनां वेदानां न सम्भवति तर्हि मानसः जपः यत्र वेदे विहितः वर्तते मानसो जपः सः मानसः जपः न सिद्ध्यति। अतः मनोवृत्तित्वे मन्त्राणां यदि मन्त्राः मनोवृत्तिरूपाः इति यदि उच्यते तदानीमेव वृत्तिरेव आवर्त्यते। तर्हि तादृश वृत्त्यात्मकमन्त्राः मनोवृत्त्यात्मकमन्त्राः एव आवर्त्यन्ते इति कृत्वा मानसः जपः यः विहितः अस्ति स च जपः उपपद्यते। अन्यथा नाम यदि नाम मनोवृत्त्यात्मकत्वं यजुरादीनां न स्वीक्रियते अर्थात् मन्त्राणां न स्वीक्रियते तदानीम् अविषयत्वात् नाम मनसः अविषयः भवति अथवा जपस्य अविषयः वा भवति। अन्यथा अविषयत्वात् मन्त्रः न आवर्तयितुं शक्यः घटादिवत्। यथा घटः नाम वस्तुरूपत्वे तस्य घटः यथा नावर्त्यते तद्वत् मन्त्राः आवर्तयितुं न शक्याः स्युः। अतः तेषाम् अवश्यमेव मन्त्राणां मनोरूपत्वम् अथवा मनोविकारत्वम् अथवा मनोवृत्तित्वं स्वीकर्तव्यम्। तथा च मानसो जपः नोपपद्यते। तत्र अनिष्टम् आपाद्यते। यदि वस्तुत्वं स्वीक्रियते अपि च मानसत्वं न स्वीक्रियते तदानीं मानसः जपः न निष्पद्यते। अतः मानसः जपः विहितः स च जपः यदि निर्वर्तनीयः अवश्यमेव मन्त्राणां मनोवृत्त्यात्मकत्वं स्वीकर्तव्यम्। मनोवृत्त्यात्मकत्वे सिद्धे एव विहितः मानसः जपः निष्पद्यते। तर्हि इदानीं तद् विहितं वा इति चेत् अवश्यमेव विहितमस्ति। तथा च विहितं नाम अत्र मन्त्राणाम् आवृत्तिर्विहिता वा इति शङ्का। इदानीं यदि मन्त्राणाम् आवृत्तिर्विहिता तदानीमेव खलु एवं वक्तव्यं भवति।
तर्हि आवृत्तिः विहिता वा इति शङ्का। तदानीम् उच्यते मन्त्रावृत्तिश्च चोद्यते बहुशः कर्मसु। बहुषु कर्मसु मन्त्रावृत्तिः चोद्यते। चोद्यते नाम अत्र चोदना विधिः, तथा च विधीयते इत्यर्थः। मन्त्रावृत्तिः बहुत्र तत्र तत्र कर्मसु विहितं आवृत्तिः विहिता अस्ति। कुत्र इति अग्रे प्रदर्श्यते। मध्ये शङ्का अक्षरविषयस्मृति आवृत्त्या मन्त्रावृत्तिः स्यादिति चेत् पूर्वपक्षः आशङ्कते मन्त्राणां तत्र घटादिवत् बाह्यद्रव्यत्वे तेषाम् आवृत्तिर्नोपपद्यते इत्यतः मनोवृत्तिरूपत्वं तेषां स्वीकर्तव्यं मन्त्राणाम् इति बोद्भिरुच्यते। तदपेक्षया अक्षरविषयस्मृत्यावृत्त्या मन्त्रावृत्तिः भवतु इति अन्यथा अनुपपत्तिं प्रदर्शयेत्। अक्षरविषयस्मृत्यावृत्त्या अर्थात् अक्षररूपाः खलु वेदाः, तर्हि तादृश अक्षरविषयकस्मृतिः। स्मृतिस्तु किं भवति? यदा अक्षराणाम् उच्चारणं क्रियते अक्षरविषयकसंस्कारं जनयति। तथा अक्षरविषयक नाम उच्चारितशब्दस्य श्रवणेन्द्रियेण यदा श्रवणं क्रियते तदानीं मनोवृत्तिः काचिदुत्पद्यते। किं विषयिणी? अक्षरविषयिणी। तदेव संस्कारः भवति। तथा च संस्काररूपेण परिणतं वर्तते। संस्कारः स्मृतिं जनयति। एवं खलु अनुभवात् संस्कारः, संस्कारेण स्मृतिः। तर्हि इदानीं संस्काररूपेण वर्तते इति कृत्वा तदेव स्मर्यते यदा, सा च स्मृतिः मनोवृत्त्यात्मिका वर्तते। अतः इदानीं मन्त्राणां मनोवृत्त्यात्मकत्वं मास्तु, स्मृतेस्तु वर्तते इत्यतः स्मृतिर्नाम अनुभूतविषयक संस्कारजन्या काचित् वृत्तिः। तदा स्मृतेः मनोवृत्त्यात्मकत्वं वर्तते। तर्हि अक्षराणां स्मृतिरस्ति। इदानीम् अक्षराणां संस्कारो वर्तते, तेन संस्कारेण स्मृतिर्जायते। अतः स्मृत्यावृत्तिः इति भवतु। अक्षरविषयस्मृत्यावृत्त्या मन्त्रावृत्तिः स्यात्। तर्हि यदि स्मृतयः आवर्त्यन्ते मन्त्राः आवृत्ता इत्येव भवन्ति। यतः मन्त्रविषयकस्मृतिः खलु अक्षरविषयकस्मृतिः, सा स्मृतिः आवर्त्यते इति अन्यथा अनुपपत्तिं प्रदर्शयति। तद्दूषयति न। नाम मन्त्रावृत्तिः स्यादिति चेन्न सिद्धान्तः उच्यते मुख्यार्थ असम्भवात्। मुख्यार्थः न सम्भवति। मुख्यार्थः कः? मुख्यार्थस्तु मन्त्रावृत्तिः। तत्र मन्त्रावृत्तिः कर्तव्या इति खलु विहिता वर्तते, न तु मन्त्रस्मृत्यावृत्तिः इति। वेदे तु किमस्ति? मन्त्राणाम् आवृत्तिः कर्तव्या इति कर्माङ्गतया तत्र तत्र कर्मसु विहितं वर्तते। मुख्यः अर्थः यः वर्तते अस्य तन्न सम्भवति। तर्हि इदानीं मन्त्र इति शब्दो वर्तते वा वेदे? प्रमाणमस्ति वा तत्र इति प्रश्नः पुनः। कुत्र अस्ति तथा? मन्त्र इति वा अथवा मन्त्र इति ज्ञायेत तादृशशब्दप्रयोगः अस्ति वा? विधिः कुत्र अस्ति तथा? तदानीं प्रदर्श्यते त्रिः प्रथममन्वाः त्रिरुत्तमाम् इति ऋगावृत्तिः श्रूयते। साक्षात् श्रुतिवाक्यं प्रदर्शयन्ति। त्रिः नाम त्रिवारम् इत्यर्थः। त्रिवारं प्रथममन्वाः, त्रिः उत्तमाम्। त्रिवारम् आदौ विद्यमान ऋक् तत् आह त्रिरुत्तमं। त्रिवारम् अग्रे विद्यमानम् इत्याशयः। तत् त्रिः इत्युक्ते को अर्थः? आवर्तनम् उच्यते तत्र। त्रिवारम् इत्यर्थः। पौनःपुन्येन एकविषयक आवृत्ति, तदेव त्रिः द्विः इत्युच्यते। तथा च त्रिवारं प्रथममन्वाः इत्यनेन कः आशयः? प्रथमं मन्त्रं त्रिवारं वदति। तर्हि इयमेव आवृत्तिरित्युच्यते। तत्र प्रथमम् इत्यनेन ऋक् उच्यते। ऋग् नाम मन्त्र एव। तथा च किं जातं? मन्त्रावृत्तिः एव अत्र साक्षात् श्रूयते। तर्हि भवद्भिः किमुच्यते? मन्त्रस्मृतिः इत्युच्यते। तथा न। अक्षरविषयकस्मृत्यावृत्तिरिति न। साक्षादेव अत्र त्रिः प्रथममन्वाः त्रिरुत्तमाम् इत्यनेन ऋगेव अभिधीयते। तादृश ऋचां मन्त्रत्वात् मन्त्राणामेव अत्र त्रिः इति कथनेन त्रिवारम् इत्यनेन आवृत्तिः ज्ञायते। तथा च मन्त्राणाम् आवृत्तिः साक्षात्
ज्ञायते इत्यतः तादृशमन्त्राणाम् आवृत्तिः यदि सम्भवेत् तदानीम् अवश्यमेव मन्त्राणां मनोमयत्वम् अथवा मनोवृत्त्यात्मकत्वं स्वीकर्तव्यम्। तत्र अर्चः अविषयत्वे तद्विषयस्मृत्यावृत्तौ च क्रियमाणायां त्रिः प्रथममन्वाः इति ऋगावृत्तिः मुख्यः अर्थश्चोदितः परित्यक्तः स्यात्। तत्र विधिः कथमस्ति? आह इत्यनेन विधिरुच्यते, वक्तव्यमित्यर्थः। त्रिः प्रथममन्वाः, त्रिरुत्तमाम्, त्रिवारं प्रथमं नाम प्रथमश्रुतऋक् ऋचाम् आवृत्तिः कर्तव्या इत्युक्ते विधि। तथा च अत्र यदि तत्र नाम कुर्थः आवृत्तौ इत्यर्थः। यदि आवृत्तौ ऋचः अविषयत्वे, यदि मन्त्राः मनसः विषयाः न भवन्ति इति यदि उच्यते तदानीं तद्विषयस्मृत्यावृत्तौ च क्रियमाणायाम् इत्युक्ते मन्त्राणां मनो अविषयत्वम् अक्षरविषयकस्मृत्यावृत्तिश्च इति द्वयं वक्तव्यम्। अक्षरविषयकस्मृत्यावृत्तिः इति अर्थः कथं प्राप्तः? यतः तत्र मनोवृत्तिभिन्न मन्त्राणाम् इत्युक्ते मन्त्राणाम् इदानीं मनोवृत्त्यात्मकत्वं न स्वीकृतं, तादृशमन्त्राणाम् आवृत्तिः न सम्भवति इत्यतः अक्षरविषयकस्मृत्यावृत्तिः प्राप्ता। तथा च मन्त्राणां मनोवृत्त्यात्मकत्वम् अस्वीकृत्य तत्र मन्त्र अक्षरविषयकस्मृत्यावृत्तिः यदि उच्यते इत्यर्थः तदानीं तत्र अर्चः अविषयत्वे तद्विषयस्मृत्यावृत्तौ च इति तत्र सन्दर्भद्वयं स्वीकृतम्। क्रियमाणायाम् आवृत्तौ च क्रियमाणायां त्रिः प्रथममन्वाः इति ऋगावृत्तिः। तत्र विधिः कथमस्ति? त्रिवारं प्रथममन्वाः इत्यनेन ऋगुच्यते। तथा च तादृश ऋगावृत्तिः मुख्यः अर्थः चोदितः। अत्र किं विहितः अस्ति? मन्त्रावृत्तिर्विहिता वर्तते कस्य? ऋचां। तादृश ऋगावृत्तिः इति यः मुख्यः अर्थः सः परित्यक्तः स्यात्। मुख्यार्थस्य परित्यागे तत्र किं प्रमाणम्? एवं खलु। अतः मुख्यार्थश्चोदितः सः परित्यक्तः स्यात्। तस्मात् मनोवृत्त्युपाधिपरिच्छिन्नं मनोवृत्तिनिष्ठम् आत्मचैतन्यम् अनादिनिधनं यजुःशब्दवाच्यम् आत्मविज्ञानं मन्त्राः। तर्हि के मन्त्राः इति अत्र स्पष्टीक्रियते। तन्मध्ये काचित् शङ्का उद्भाविता टीकायां। ननु एवं स्वाध्यायो अध्येतव्यः इत्यादौ वाचनिके जपे च मन्त्राणाम् उच्चारणं तदावृत्तिश्च अवगम्यते। तेषां मनोवृत्तित्वपक्षे कथमुच्चारणकर्मत्वं सम्भवति? मध्ये शङ्का कृता। इदानीं स्वाध्यायो अध्येतव्यः इति विधि, तेन विधिना समग्रस्य वेदस्य अध्ययनं कर्तव्यमिति ज्ञायते। तत्र वेदाध्ययनं नाम कथं भवति? गुरुमुखात् मन्त्रान् श्रुत्वा तदुच्चारण अनुच्चारणक्रमेण भवति खलु। तर्हि मन्त्रं श्रुत्वा तदेव पुनः अनुच्चारयत्। तादृश उच्चारणं नाम कोऽर्थः भवति अत्र? तदपि आवृत्तिरेव, मन्त्राणाम् आवृत्तिः इत्येव उच्यते। आवृत्तिः कर्तव्या इत्येव उच्यते। नाम तत्र यथा गुरुर्वदति तथा आवृत्तिः कर्तव्या। एकवारं गुरुर्वदति, द्विवारं शिष्यः वदति, पुनः एकवारम् उक्तस्य पुनः पञ्चवारं, पुनः एकवारम् उक्तस्य 10 वारं सः अभ्यासं करोति। तर्हि अत्र किं वर्तते? अभ्यासः अस्ति। अभ्यासो नाम पुनरावृत्ति। आवृत्तिरस्ति इति एकं। द्वितीयं किं? शब्दरूपत्वम् अस्य उच्चारणम् इदम्। अतः उच्चारणे नाम उच्चारण अनुच्चारणरूपस्यापि आवृत्तेः वर्तमानत्वात् स्वाध्यायोऽध्येतव्य इत्युक्ते एतादृशः अभ्यासः अत्र स्वीकृतः। वेदाध्ययनं कर्तव्यम् इत्यस्य का आशयः भवति? गुरुः यथा उच्चारयति तत् श्रुत्वा तद्वदेव उच्चारणं कर्तव्यं पौनः पुन्येन इति ज्ञायते। तदानीं किं भवति? तस्मिन् पक्षे मनोवृत्तित्वं नास्ति खलु। इदानीं सः पक्षः विचार्यमाणः अस्ति। यदि
तत्र अ, न मनोवृत्तित्वं स्वीकृत्य परीक्षते मनोवृत्तित्वम् अस्ति इति स्वीकृत्य उच्यते मनोवृत्तित्वं भवद्भिरुच्यते मन्त्राणां स्वाध्यायोऽध्येतव्यः इत्यनेन मन्त्राणाम् आवृत्तिरुच्यते सा च आवृत्तिः शब्दात्मिका वर्तते वाग्व्यापाररूपा वर्तते इदानीं मनोवृत्तिरूपत्वे एवं रूपेण उच्चारण अनुच्चारणं कथं सम्भवति इति प्रश्नः वाचनिके जपे च अपि च वाचनिके जपे इत्युक्ते शब्दरूपः जपः भवति जपः इत्युक्ते इदानीं तस्य उच्चारणम् उच्चैः क्रियते तर्हि तदानीं किं क्रियते तद् वाचनिकं भवति वाग्रूपं भवति अतः तदानीं तु उच्चारणं कर्तव्यं भवति तथा च तस्मिन् च मन्त्राणाम् उच्चारणं तदावृत्तिश्च अवगम्यते तत्र उच्चारणं कर्तव्यम् आवृत्तिश्च कर्तव्या इति द्वयमपि ज्ञायते अभ्यासोऽपि अनन्तरं तस्य उच्चारणमपि ज्ञायते तेषां मनोवृत्तित्वपक्षे कथमुच्चारणकर्मत्वं सम्भवति यदि तेषां मनोवृत्तित्वपक्षे मन्त्राः यदि मनोवृत्तिरूपाः इत्युच्यते तदानीम् उच्चारणकर्मत्वं नाम कर्मत्वं कुत्र वर्तते मन्त्रे वर्तते तादृशमन्त्राणाम् उच्चारणकर्मत्वं कथं सिद्ध्यति कथं मन्त्राणाम् उच्चारणं कर्तव्यमिति ज्ञायते कुतः मन्त्राणाम् इदानीं मानसत्वं मनोमयत्वं मनोवृत्त्यात्मकत्वं तेषां तर्हि तेषाम् उच्चारणं कथं सम्भवति मनोवृत्त्यात्मकं चेत् तथा च अध्ययनविद्यादेः मुख्यार्थपरित्यागप्रसङ्गः तदानीं स्वाध्यायो अध्येतव्यः इत्यत्र गुरुमुखा नाम गुरूच्चारण अनुच्चारणरूप अध्ययनम् अत्र विवक्षितम् तर्हि तदेव मुख्यार्थः स एव इदानीं बाधितः स्यात् अथवा विरुद्धः वा स्यात् अतः तदेव परित्यक्तः स्यात् अध्ययनविद्यादेः मुख्यार्थपरित्यागप्रसङ्गः स्यात् इति चेत् तदानीं सिद्धान्तिना उच्यते न मानसजपविध्यनुसारेण मनोवृत्तिरूपवेदानाम् अध्ययनादेः बाह्यशब्दद्वारकतया गौणत्वोपपत्तेः तदानीम् उच्यते स्वाध्यायोऽध्येतव्यः इत्यत्र गुरूच्चारण अनुच्चारणक्रमेण अध्ययनं कर्तव्यम् इति यद्वर्तते तत्र मानसजपविध्यनुसारेण मनोवृत्तिरूपवेदानाम् अध्ययनादेः बाह्यशब्दद्वारकतया अर्थात् मनोवृत्तिरूपाः एव मन्त्राः तेषां मनोवृत्तिरूपाणां मन्त्राणां तत्र बाह्यशब्दाः ये भवन्ति ते अभिव्यञ्जकाः भवन्ति तथा च बाह्यशब्दं द्वारीकृत्य अत्र किमुक्तम् इति चेत् तादृशशब्देष्वेव मन्त्रत्वम् उक्तम् इत्युक्ते बाह्याः ये शब्दाः बाह्याः शब्दाः नाम इदानीम् उच्चारणेन यः शब्दः अभिव्यज्यते तादृशशब्दैः तादृशशब्दद्वारा मन्त्राणाम् उच्चारणम् अनुच्चारणं भवति अध्ययनं च भवति इत्यतः द्वारकारणं यद्वर्तते शब्दरूपं तस्मिन्नेव किं तत्र कस्य प्रयोगः क्रियते मन्त्रशब्दप्रयोगः क्रियते इदानीं किं जातं द्वारकारणमित्यतः तत्रैव मन्त्रशब्दः प्रयुक्तः तथा च शब्देषु इदानीं मन्त्र इति शब्दप्रयोगः कृतः वस्तुतः सः गौणः न मुख्यः वस्तुतः मन्त्रशब्दप्रयोगः कुत्र कर्तव्यः मनोवृत्तौ तथा च अत्र मनोवृत्तीनाम् अभिव्यञ्जकत्वं शब्दानाम् अस्ति इति कृत्वा शब्देष्वेव मन्त्रशब्दवाच्यत्वम् आगतम् तच्च गौणम् इत्यर्थः तथा च गौणत्व उपपत्तेः न चात्र विनिगमनाविरहः इति वाच्यं मानसजपस्य फलाधिक्यश्रवणेन तस्यैव मुख्यतया न्याय्यत्वात् इदानीं किं विनिगमकं कोऽर्थः विनिगमकं नाम इदानीं मानसः यः जपः वर्तते स एव कर्तव्यः स एव तत्र विवक्ष्यते इति कथम् एवं रूपेण आवृत्तिरूप उच्चारण अनुच्चारणरूपं वा अथवा वाचनिकजपो वा अत्र सम्भवति खलु इति चेत् तत्र मानसः जपः यः वर्तते तस्यैव श्रेष्ठत्वं तस्यैव फलाधिक्यं श्रुतम् इत्युक्ते साक्षात् यः सशब्दम् उच्चारयति तदपेक्षया तेन यत् फलं प्राप्यते जपकरणसमये यदि सशब्दम् उच्चारयति नाम किञ्चित् उच्चस्वरेण वदति तदपेक्षया किमपि अनुक्त्वा केवलं मनोवृत्तीनाम् अभ्यासं करोति चेत् मानसरूप ध्यानं करोति चेत् अथवा तत्र
आवृत्तिं करोति चेत् इतोपि फलस्य आधिक्यमुक्तं, फलस्य अतिशयत्वम् उक्तं। कुत्र? श्रुतावेव। अतः मानसजपस्य फलाधिक्यश्रवणेन किं ज्ञायते? मानसजपस्यैव मुख्यत्वं ज्ञायते। तर्हि इदानीं वाचनिकजपः यः वर्तते तस्य गौणत्वम् आगतम्। अतः फलम् अधिकं श्रूयते इत्यतः यदि तन्न स्यात्, नाम मनोवृत्त्यात्मकत्वं तस्य न स्यात्, तर्हि मानसस्य जपस्य विधिरपि न स्यात्, एवमेव तस्य फलाधिक्यमपि न स्यात्। मानसजपः विहितः, न केवलं विहितः, अपि तु शब्दात्मक अथवा वाचनिकजपापेक्षयापि मानसस्य जपस्य फलाधिक्यं श्रुतम्। अतः अनेनैव आशयेन मानसः जपः तत्र नोपपद्यते इति पूर्वमुक्तम्। अतः तस्य अनुपपत्तिपरिहाराय किमुच्यते? इदानीं मन्त्राणां मानसत्वं स्वीकर्तव्यमेव, नाम मनोवृत्त्यात्मकत्वं स्वीकर्तव्यमेव। अयञ्च पक्षः सर्वत्र वार्तिकादिष्वपि स्वीकृतः। तस्मात्, तस्मात् नाम कोऽर्थः? एवं रूपेण मानसः जपः विहितः वर्तते इत्यतः तादृशमानसस्य जपस्य आवृत्तिः, नाम जपः नाम आवृत्ति, तादृश आवृत्तिः यदि सम्भवेत् अवश्यमेव मन्त्राणां मनोवृत्तिरूपत्वं स्वीकर्तव्यम्। इदानीं प्रश्नः, मनोवृत्तिरूपत्वम् इति यदि केवलं वृत्तिरूपत्वं स्वीक्रियते वा, इतोपि कश्चन विशेषः अस्ति वा इति आशङ्का। कुतः? यदि केवलं मनोवृत्तिरूपत्वं तस्य स्वीक्रियते, मनोवृत्तीनाम् अनित्यत्वम् उच्यते। यदा घटविषयकवृत्तिरुत्पद्यते तदानीम् अस्ति, पुनः क्षणाभ्यन्तरे पटविषयकवृत्तिरुत्पद्यते यदा, नाम स्वविजातीयवृत्तिः यदा उत्पद्यते तदानीं परस्मिन् क्षणे नाम उत्पन्नया वृत्त्या पूर्वस्मिन् क्षणे उत्पन्ना वृत्तिः निवर्त्यते अथवा बाध्यते। अतः वृत्तीनाम् अयं स्वभावः यत् क्षणिकत्वमिति। प्रतिक्षणं नूतनवृत्तयः उत्पद्यन्ते, उत्पत्तव्यमेव इति नियमः नास्ति। ध्यानादिषु दीर्घकालपर्यन्तं धारावाहिकबुद्धिः भवितुमर्हति, किन्तु वृत्तीनाम् अयं स्वभावः यत् स्वविजातीयवृत्त्या अथवा अन्यवृत्त्या अन्यस्य अपूर्वतनवृत्तेः, नाम स्व अग्रिमक्षणे सोत्पत्ति अग्रिमक्षणे उत्पन्नया वृत्त्या स्वस्य नाशः इति वृत्तीनां स्वभावः। एतावता किं जातं? वृत्तिः अनित्या इति जातम्। वृत्तिरनित्या चेत् मन्त्राणामपि वृत्त्यात्मकत्वात् मन्त्राणामपि अनित्यत्वप्रसङ्गः। अस्तु मन्त्राणाम् अनित्यत्वप्रसङ्गः, अस्तु मन्त्राणाम् अनित्यत्वमिति चेत् तदिष्टापत्तिः न अनिष्टापत्तिः। कुतः अनिष्टमापद्यते? किम् अनिष्टं? मन्त्राः वेदाः, तर्हि वेदाः अनित्याः इति जायते। यदि मनोवृत्त्यात्मकत्वं तेषां स्वीक्रियते, वेदाः एव अनित्याः इति जातम्। अतः इदमुच्यते, मन्त्राः मनोवृत्त्यात्मकाः इत्युक्ते जडाः अनित्याः इत्यपि न, तादृशप्रसङ्गोऽपि न। कुतः? मनोवृत्ति उपाधि परिच्छिन्नं मनोवृत्तिनिष्ठम् आत्मचैतन्यम् अनादिनिधनं यजुःशब्दवाच्यम् आत्मविज्ञानं मन्त्रा। अतः मन्त्राः नाम केवलं वृत्त्यात्मकाः अथवा जडाः एवमेव अनित्याश्चैति न, आत्मरूपत्वं तेषां वर्तते इत्युच्यते। आत्मरूपत्वमस्ति चेत् नित्यत्वम् आगतं। तत् कथमिति विव्रियमाणमस्ति। मनोवृत्त्युपाधि परिच्छिन्नम् इति तत्र प्रथमं पदं पश्यामः। तत्र मनोवृत्ति उपाधि परिच्छिन्नम् इत्युक्ते मनोवृत्तिः एव उपाधिः अस्ति। तादृश उपाधि परिच्छिन्नं यद् आत्मविज्ञानं वर्तते तदेव मन्त्रः। कुतः? अस्माकं मते तावत् यथा तत्र वेदान्तपरिभाषादिषु उक्तं, ये ये पदार्थाः वर्तन्ते ते सर्वेपि पदार्थाः आत्मनि कल्पिताः वर्तन्ते। कुतः? आत्मैव अधिष्ठानं, तथा च आत्मा स्वस्मिन् आश्रित अविद्यया सर्वमिदम् अवभासयति, तदेव विवर्तः इत्युच्यते।
तथा च आत्मनि इदं सर्वं परिकल्पितम् इदं सर्वं यदयमात्मा अनन्तरं सर्वं खल्विदं ब्रह्म इत्यादि वाक्यैः ब्रह्मणः सर्वव्यापकत्वम् उच्यते सर्वाधारत्वं च उच्यते आधारत्वं नाम अधिष्ठानत्वम् अधिष्ठानत्वं नाम कोऽर्थः भ्रमोपादान अज्ञान विषयत्वम् तादृश अज्ञान भ्रमकारणीभूत अज्ञानं यद्वर्तते तस्य अधिष्ठानत्वम् इत्युक्ते सर्वमपि अत्र आरोपितमेव घटपटादिकं सर्वमपि पारमार्थिकदृष्ट्या अवलोकयामश्चेत् नेह नास्ति किञ्चन अतोऽन्यदार्थम् इत्यादि वाक्यैः द्वितीयस्य मिथ्यात्वं ब्रह्मभिन्नस्य सर्वस्यापि मिथ्यात्वं मिथ्यात्वं नाम केवलं भासते इत्यर्थः क्वचिदपि उपादौ सत्त्वेन प्रतीयमान योग्यत्वं तत्र वर्तते तावदेव प्रतीयमानत्वं वर्तते किन्तु त्रिकाल अबाध्यत्वं तु नास्ति अतः त्रिकाल अबाध्यत्व भिन्नत्वे सति क्वचिदपि उपाधौ सत्त्वेन प्रतीयमानत्वं मिथ्यात्वम् इत्युक्तम् तर्हि इदानीं प्रपञ्चस्य मिथ्यात्वम् अस्ति अतः अत एव प्रपञ्चः केवलं भासते किन्तु नास्ति तर्हि तत् जगद् यदि वस्तुतः नास्ति चेत् भ्रमः इति जातं भासते नास्ति तर्हि तस्य आरोपितत्वं वक्तव्यम् आरोपस्तु अधिष्ठानं विना न सम्भवति यतः तत्पूर्वमुक्तं एकवारं किमिति निरधिष्ठानभ्रमः न सम्भवति इति अस्माकं मते स्वीक्रियते यदा यदा भ्रमः अथवा यत्र यत्र भ्रमः तत्र तत्र अधिष्ठानम् अवश्यमेव भवेत् अत एव परत्र पूर्वदृष्टावभास इत्युक्तं तर्हि इदानीं शून्यवादस्य निराकरणम् अनेनैव भवति तथा च किं जातं यदि भ्रमः स्यात् तर्हि अवश्यमेव साधिष्ठानकः एव सः स्यात् इति नियमः एतेन किं ज्ञायते जगतः अधिष्ठानं किं स्यात् चैतन्यमेव तत्र श्रुतिप्रमाणमपि वर्तते युक्तिरपि वक्तुं शक्यते तथा च आरोपितत्वादेव नाम प्रपञ्चस्य आरोपितत्वं श्रुत्या उच्यते तर्हि प्रपञ्चस्य आरोपितत्वादेव आरोप्याधिष्ठानं किञ्चित् स्यात् तदेव ब्रह्म इत्युच्यते तर्हि इदानीं ब्रह्म सर्वत्र अस्ति न केवलं सर्वत्र अस्ति सर्वत्र नाम कोऽर्थः जगति सर्वत्र इति नार्थः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि इति श्रुतिर्वदति कोऽर्थः जगद् यावद् नाम ब्रह्म यावद् वर्तते तस्य पादांशेन जगदस्ति इत्यस्य कोऽर्थः जगदतिरिच्यापि ब्रह्म वर्तते अनेन किं ज्ञायते सर्वत्र वर्तते सर्वव्यापकत्वं ब्रह्मण किन्तु जगत् स्वकारणं सर्वं व्याप्य न तिष्ठति यावती मृत्तिका तावान् घटः न तस्य एकांशेन घटः भवति अतः एकांशेन स्थितो जगत् इति स्वेन भगवतापि तत्र भगवद्गीतायाम् उच्यते अतः एकांशेन स्थितो जगत् तर्हि इदानीं सर्वत्र ब्रह्म चैतन्यं व्याप्तं वर्तते तस्मिन् चैतन्ये जगदिदम् आरोपितमस्ति तर्हि चैतन्येव सर्वम् आरोपितम् इति कृत्वा तत्र मनोवृत्तयः याः वर्तन्ते ताः अपि मनोवृत्तयः चैतन्ये एव अधिष्ठिताः वर्तन्ते खलु अतः मनोवृत्त्यवच्छिन्न चैतन्यं यद्वर्तते केवलं मनोवृत्ति इति स्वीकर्तुं न शक्यते इदानीं कुतः अचेतनस्य स्वयं स्थितिः नास्ति स्वातन्त्र्येण स्थितिर्नास्ति तर्हि इदानीं किं वक्तव्यं मनोवृत्तयः याः वर्तन्ते ताः वृत्तयः मनोवृत्त्यदि अवच्छिन्न चैतन्ये आश्रिताः सन्ति तर्हि यदा ज्ञानमित्युच्यते अथवा यत्किञ्चित् भासते इत्युच्यते प्रकाश्यते इत्युच्यते तदानीं चैतन्यस्यैव तत्र प्रकाशः भवति तदवच्छिन्न चैतन्यस्यैव प्रकाशः भवति तर्हि इदानीं मन्त्राः नाम के इति चेत् मनोवृत्त्यवच्छिन्न चैतन्यरूपाः इति तावत्पर्यन्तं वक्तव्यं भवति तदेव अत्र उच्यते मनोवृत्त्युपाधिपरिच्छिन्नं किम् अनादिनिधनम् आत्मविज्ञानम् इत्युक्तम् अग्रे अस्ति आत्मविज्ञानमिति तर्हि आत्मविज्ञानमेव मन्त्राः
आत्मविज्ञानं नाम आत्मरूपाः मन्त्राः, चेतनरूपाः मन्त्राः। यतः चैतन्यं विना न किमपि भासते अत्र, अतः अन्ततो गत्वा उदाहरणार्थं शुक्तिरजतम् इति यदि अस्माभिः दृष्टान्तीक्रियते तत्रापि शुक्त्यवच्छिन्नचैतन्यमित्येव वक्तव्यम्। अर्थात् रजतं कुत्र अस्ति इति चेत् शुक्तौ अस्ति इति न, शुक्त्यवच्छिन्नचैतन्ये दृश्यते। तथा च चैतन्यमेव रजतरूपेण विवर्तते। तथा च विवर्तवादे तावत् समग्रजगतः एव चैतन्यस्य विवर्तरूपत्वात् सकलमपि चैतन्ये वर्तते। अन्ततो गत्वा सकलस्यापि चैतन्यसम्बन्धः वक्तव्य एव भवति, तद्विना कस्यापि भासः न भवति। तथा च इदानीं मन्त्राणां मनोवृत्तित्वम् इत्येतावता तेषां केवलमनोवृत्तित्वं नास्ति, तथा सति जडत्वम् एवमेव अनित्यत्वम् इत्युभयमपि तत्र आपद्येत। किन्तु इदानीं मनोवृत्तिर्नाम मनोवृत्ति उपाधि, मनोवृत्तिरेव उपाधि, तेन उपाधिना परिच्छिन्नं किं भवति? चैतन्यं भवति। अतः मनोवृत्त्युपाधिपरिच्छिन्नं मनोवृत्तिनिष्ठं, मनोवृत्तिनिष्ठमित्युच्यते। मनोवृत्तावपि चैतन्यमस्ति, चैतन्यं भासते, अतः मनोवृत्तिनिष्ठम् आत्मचैतन्यं यद्वर्तते तदेव अनादिनिधनम्। आत्मचैतन्यं तु तस्य आदिरपि नास्ति, तत्र नाशोऽपि नास्ति, अतः अनादिनिधनम्, अनादिनिधनं यजुःशब्दवाच्यं। किन्तु कथं उच्यते? यजुः इत्युच्यते। तथा च मनोवृत्त्यात्मकं मनोवृत्त्युपाधिपरिच्छिन्नं मनोवृत्तिनिष्ठम् आत्मचैतन्यमेव अत्र यजुः इति कथ्यते। तादृश आत्मविज्ञानमेव मन्त्राः इति कथ्यन्ते। तथा च इदानीं मन्त्राणाम् आत्मचैतन्यात् अभेदः उक्तः एवं रूपेण। यदि एवं रूपेण चैतन्य तेषां चेतनत्वमेव उच्यते तर्हि मन्त्राः नित्याः जाताः। यदि मन्त्राः नित्याः, वेदस्य अनित्यत्वं निराकृतं भवति। तर्हि इदानीं वेदस्य मनोमयत्वं स्वीक्रियते चेत्, मनोवृत्त्यात्मकत्वं स्वीक्रियते चेदपि वेदस्य अनित्यत्वमिति दोषः नायाति इत्यर्थः। तथा च यया वृत्त्या बाह्यः वेदः विषयीक्रियते तद्वृत्त्यनुगतचैतन्येनापि सह विषयीक्रियते। अतः चैतन्यमेव मुख्यवेदचैतन्यस्य तदुपाधिभूतवृत्तेश्च कल्पिततादात्म्यसत्त्वात् वेदानां सृष्टिप्रलयादिश्रवणं पूर्वोक्त आवृत्त्यादिकं सर्वं चैतन्यस्यैव भवति इति न कोऽपि विरोधः। इत्येवं रूपेण तस्य चेतनात्मकत्वम् उक्तम्। एवञ्च नित्यत्वोपपत्तिर्वेदानाम्, एवम् इदानीं वेदस्य नित्यत्वं वक्तव्यं भवति। तथा च आत्मचैतन्य अभिन्नत्वादेव मन्त्राणां किमागतं? नित्यत्वम् आगतम्। अन्यथा विषयत्वे रूपादिवदनित्यत्वं च स्यात् नैतद्युक्तम्। अन्यथा विषयत्वे इत्युक्ते अन्यथा केवलं मनोवृत्तिमात्रत्वं स्वीकृत्य अथवा शब्दमात्रत्वं वा वेदानां यदि स्वीक्रियते तदानीं तत्र विषयत्वम् आगतम् इति कृत्वा यो यः तत्र विषयः स सर्वोऽपि जडः, अतः जडत्वम् आपद्येत मन्त्राणां वेदानाम्। अन्यथा विषयत्वे रूपादिवदनित्यत्वं च, यथा रूपं विषयः अतएव रूपम् अनित्यम् इति व्याप्तिरस्ति। यद्यत् विषयः तत् सर्वम् अनित्यम्, अतः रूपादिवत् अनित्यत्वं च स्यात् नैतद्युक्तम्। वेदानाम् अनित्यत्वं न युक्तम्। कुतः? सर्वे वेदा यत्रैकं भवन्ति समानसीन आत्मा जनानाम् इति मन्त्रः। सर्वे वेदा यत्र एकं भवन्ति सः मानसीनः आत्मा जनानाम् इति श्रुतिः नित्यात्मना एकत्वं ब्रुवत् ऋगादीनां नित्यत्वे समञ्जसा स्यात्। इत्युक्ते अत्र ऋगादीनां वेदानाम् आत्मत्वमुक्तम्। यत्र सर्वे वेदाः एकं भवन्ति सः मानसीनः आत्मा इत्युक्तम्। तथा च वेदानां मानसीन आत्मत्वमुक्तम्। तस्य कोऽर्थः? तत्र उच्यते यत्र इत्यस्य चिदेकरसे आत्मनि एकतां गच्छन्ति वेदाः, एकतां गच्छन्ति सः मानसीनः आत्मा। मानसीनः नाम
मनसि साक्षितया वर्तमानः सर्वेषां जनानाम् आत्मा वर्तते। आत्मा नाम अत्र वास्तवस्वरूपम् इत्यर्थः। अतः यत्र वेदाः यस्मिन् चिदेकरसे आत्मनि एकतां गच्छन्ति सः मनसा साक्षीक्रियमाणः साक्षितया वर्तमानः यः वर्तते सः सर्वेषां जनानां स्वरूपं स्वरूपं नाम यत्र आत्मशब्देन स्वरूपम् उच्यते तथा च स्वरूपम् इत्युक्ते आत्मरूपत्वमेव आगतं तथा च मन्त्राणाम् एवं रूपेण वेदानाम् आत्मरूपत्वम् आत्माभिन्नत्वम् एवं रूपेण ऋगादीनां कार्यत्वेन अनित्यत्वं निवारितं तेषां ऋगादीनाम् आत्मत्वं च आत्माभिन्नत्वं च प्रतिपादितम्। अनन्तरं एवं रूपेण यदि मन्त्राणाम् आत्माभिन्नत्वं स्वीक्रियते तदानीमेव सर्वे वेदा यत्रैकं भवन्ति समानसीनात्मा इत्यादि श्रुतीनाम् अविरोधः भवति सामञ्जस्यं भवति। द्वितीय मन्त्रवर्णमपि उदाहरन्ति ऋचो अक्षरे परमे व्योमन् यस्मिन् देवा अधिविश्वे निषेदुः। ऋचः अक्षरे परमे व्योमन् परमे व्योमन् यथा व्योम आकाशः व्यापकः परमश्च वर्तते देशतः अपरिच्छिन्नः तादृशे आकाशे अक्षरे तादृशे अक्षरे इत्यर्थः। नाम यथा आकाशः व्यापकः तादृश व्यापके अक्षरे यस्मिन् देवा अधिविश्वे निषेदुः अर्थात् तत्र सर्वकारणत्वात् परमत्वं विभुत्वम् इत्यर्थः। तादृश विभुत्वादिभिः व्योमसदृशे अक्षरे अक्षरे नाम न क्षरतीत्यक्षरम् अर्थात् नाशरहिते यस्मिन् ब्रह्मणि देवाः अधिविश्वे निषेदुः। देवाः नाम ब्रह्मादयः सर्वेपि अधिनिषेदुः नाम उपरिभावेन स्थिताः वर्तन्ते। तादृश संसार अस्पृष्टे ब्रह्मणि स्वरूपत्वेन ते स्थिताः सन्ति इत्यर्थः। तथैव ऋचः अपि ऋचो अक्षरे परमे व्योमन् इति मन्त्रः तथा च ऋचः अपि ऋचो नाम अत्र वेदाः इत्यर्थः तस्मिन् स्थिताः इत्यर्थः। तथा च किं जातम् इति चेत् ऋचो अक्षरे परमे व्योमन् यस्मिन् देवादिविश्वे निषेदुः इत्यादि मन्त्रवर्णानाम् आत्माभिन्नत्वं स्वीक्रियते चेदेव आत्मरूपत्वं स्वीक्रियते चेदेव उपपत्तिर्भवति अविरोधः भवति इत्यतः केवलमनोवृत्तित्वम् अस्माभिः न स्वीक्रियते। केवलमनोवृत्तित्वे जडत्वमिति दोषः जडत्वे सति अनित्यत्वमिति दोषः तदानीं वेदानाम् अनित्यत्वप्रसङ्गः स्यात्। अतः मनोवृत्तिरूपत्वम् इत्युक्ते मनोवृत्ति उपाधिपरिच्छिन्नम् आत्मविज्ञानमेव मन्त्राः आत्मविज्ञानमेव मन्त्रशब्दवाच्यं भवति इत्यर्थः। इत्येतावता शिरस्त्वं मन्त्रस्य कथम् इति विषयः समाप्तः। तत्र तस्य यजुरेव शिरः इति यजुषां शिरस्त्वमुक्तं मनोमयस्य तादृश यजुषां शिरस्त्वं कथम् इति एतावत्पर्यन्तं विचारः कृतः। इतः परं ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः एवञ्च ऋक् एवञ्च साम इति पूर्वमुक्तत्वात् तेषामपि विवरणं कृतम्। अग्रे आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति मन्त्रत्रयमस्ति वाक्यत्रयम्। तत्र आदेश आत्मा इत्यस्ति। इदानीम् एतादृशस्य मनोमयस्य आत्मा कः इति चेत् आदेश। कः आदेशः? आदेशो अत्र ब्राह्मणम् अतिदेष्टव्यविशेष अनतिदिशति विशेषान् अतिदिशति इति अतिदेष्टव्यविशेषान् अतिदिशति इति आदेश। अतिदिशति इति आदेश। तत्र अतिदेष्टव्यविशेषाः इत्युक्ते कर्तव्यविशेषाः इत्यर्थः। तादृशकर्तव्यविशेषान् इदम् एवं कर्तव्यम् इति अतिदिशति अतएव आदेशः इत्युच्यते। तथा च उपदिशति इत्यर्थः। आदिशति नाम अत्र अतिदिशति नाम उपदिशति इत्यर्थः। अतः आदेशः अत्र ब्राह्मणम्
ब्राह्मणवाक्यं यद्वर्तते ब्राह्मणं यद्वर्तते तदादिशति विधिवाक्यं विधीयते किञ्चित् तेन अतः आदेशः अत्र ब्राह्मणम् अतिदेष्टव्यविशेषान् अतिदिशति कर्तव्यं बोधयति अग्निष्टोमेन ज्योतिष्टोमेन स्वर्गकामो यजेत यजेत इत्यस्ति तथा च एतादृशविधिवाक्यैः किञ्चित् कर्तव्यं बोध्यते उपदिश्यते च अतः ब्राह्मणम् आदेशः आदेशः उच्यते तदेव अत्र आत्मा इत्युच्यते अनन्तरम् अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा इत्यस्ति अथर्वाङ्गिरसः अथर्वणा अंगिरसा च दृष्टाः मन्त्राः ब्राह्मणञ्च शान्तिकपौष्टिकादिप्रतिष्ठा हेतुकर्म प्रधानत्वात् पुच्छं प्रतिष्ठा अत्र अर्थद्वयं स्वीकृत्य भाष्यकाराः तत्र व्यवस्थां कुर्वन्ति व्याख्यानं कुर्वन्ति प्रतिष्ठा इत्युक्ते कुत्र मन्त्राणां प्रतिष्ठादिकर्मसु प्रयोगो वर्तते अत्र तावत् कः वेदः अत्र स्वीकृतः प्रतिष्ठा शब्देन अथर्वाङ्गिरसः स्वीकृतः अथर्वणा अंगिरसा च दृष्टाः मन्त्राः ब्राह्मणञ्च इत्युक्ते तादृश अथर्ववेदादि मन्त्राः अनन्तरम् अंगिरसाः इत्युच्यते तत्र तत् शाखा इत्यर्थः तत्र ते मन्त्राः विशेषेण कुत्र उपयुज्यन्ते इति चेत् शान्तिक पौष्टिक प्रतिष्ठादि कार्येषु प्रतिष्ठापि कार्यं वर्तते खलु अतः तत्साम्यात् अत्र अथर्वाङ्गिरसः पुच्छं पुच्छशब्देन पुच्छं नाम प्रतिष्ठा कारणम् इत्यर्थः प्रतिष्ठा नाम आश्रयः आधारः प्रतिष्ठति इति प्रतिष्ठा तादृशस्य आधारभूतः इति कृत्वा तद्हेतुभूतत्वात् प्रधानत्वाच्च अथर्वाङ्गिरसस्य अत्र पुच्छत्वं निर्दिश्यते इति प्रतिष्ठाकर्मसु प्रतिष्ठादिकर्मसु शान्तिक पौष्टिक प्रतिष्ठादिकर्मसु एतेषां विनियोगः भवति इति कृत्वा एते एव प्रतिष्ठाः तदप्येष श्लोको भवति मनोमयात्मप्रकाशकः पूर्ववत् श्लोकः नाम मनोमयत्वप्रकाशकः मन्त्रः अयं वर्तते पूर्ववत् पूर्ववत् नाम पूर्ववत् तस्य व्याख्यानं कर्तव्यम् इत्यर्थः नाम मनोमय अवयव यजुरादिप्रकाशकः अयं मन्त्रः इति अर्थः एतावता तृतीयः अनुवाकः समाप्यते ततः परं चतुर्थः अनुवाकः आरभ्यते उक्ते विषये सन्देहाः सन्ति वा यजुरादीनां कथं मनोमयत्वम् इत्यादि अस्तु अनन्तरमपि प्रष्टुं शक्नुवन्ति इदानीं चतुर्थानुवाकः यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तरात्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः कृतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति चतुर्थः अनुवाकः तत्र विज्ञानमयस्य नाम मनोमयस्य स्वरूपं किञ्चित् उक्त्वा अनन्तरं विज्ञानमयकोशस्यापि प्रवेशः भवति नाम विज्ञानमयकोशस्य अवयवकल्पना अस्मिन् अनुवाके क्रियते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति तस्य पूर्वस्य प्राणमयस्य एषः एव आत्मा शारीरः प्राणमयस्य आत्मा कः इति चेत् अयं मनोमयः यथा पूर्वपूर्वतनकोशानाम् आत्मानः भवन्ति प्रतिष्ठाः भवन्ति अग्रेतनकोशाः अतः तत्र प्राणमयस्य एषः आत्मा शारीरः शरीरे प्राणमये भवः शारीरः अत्र शरीरशब्देन प्राणमयः स्वीक्रियते पूर्वतनकोशः स्वीक्रियते तस्य कोशस्य तस्मिन् कोशे भवः विद्यमानः शारीरशब्देन उच्यते अतः अत्र प्राणमयस्य शारीरः भवति मनोमयः यतो वाचो निवर्तन्ते इत्युच्यते वाचाम् अविषयत्वम् इत्यर्थः यतः यस्मात् वाचः नाम वागादयः वागादीनि इन्द्रियाणि निवृत्तानि भवन्ति
यद्विषयीकर्तुं न शक्नुवन्ति इत्यर्थः। कथं केन सह निवर्तन्ते? अप्राप्य मनसा सह। तर्हि केवलं वागादीन्द्रियाणि इत्येव न, अन्तःकरणमपि तत्प्रकाशयितुं समर्थं नास्ति इत्यर्थः। अप्राप्य मनसा सह इति तत्र विवरणं टीकायां वर्तते विस्तृततया। तथा च यतः चिदेकरसाद् आनन्दात् मनसा सह वाचः तमप्राप्य निवर्तन्ते तं ब्रह्मणः स्वरूपभूतम् आनन्दं मनोमयस्य शिरःपक्षादिरूपं विद्वान् उपासीनः कदापि न बिभेति इति योजना। अग्रे आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति इत्यस्ति। नाम एवं रूपेण स्वरूपभूतम् आनन्दं मनोमयस्य शिरःपक्षादिरूपं यः विद्वान् उपास्ते तस्य भयं भीतिः न भवति, तस्य कदापि भीतिर्न भवति इति अत्र उच्यते। आनन्दं ब्रह्मणो विद्वान् इत्युक्ते एतादृशकोशपरम्परायाम् एकैकस्यापि उपासनं कृत्वा यः अनन्तरं तत् स्वरूपं प्राप्नोति अथवा जानाति तस्य भयं न भवति। भयं न भवति इत्यस्य का आशयः? द्वितीयाद्वै भयं भवति इति श्रुतिर्वदति। वस्तुतः एकमेवाद्वितीयं ब्रह्म सदैव सौम्येनमग्रासीत् एकमेवाद्वितीयम् इत्यादिना एकत्वं ज्ञायते। एकत्वं नाम तत्र द्वैतं नास्ति इत्यर्थः। तर्हि द्वैतं नास्ति इत्युक्ते किमस्ति? एकत्वं वर्तते। अतः एवं रूपेण यः केवलम् एकं पश्यति सः तस्य भयकारणं न भवति। भयकारणं किं? द्वितीयं। द्वितीयाद्वै भयं भवति। द्वैतमेव भयं। द्वैतं नाम शीतम् उष्णं सुखं दुःखम् इत्यादि द्वन्द्वभावः। तर्हि द्वितीयस्य भावस्य वर्तमानत्वे एव भयम्। इदानीं तु सः एवं रूपेण कोशादिविवेचनेन अन्ततो गत्वा ब्रह्मैव साक्षात्करोति इत्यतः आनन्दं ब्रह्मणो विद्वान्, यः ब्रह्मणः आनन्दः इति विद्वान् जानाति तस्य कदापि कस्माच्चिदपि भयं न भवति। सः न बिभेति कदाचन, कदापि भयं न प्राप्नोति। इत्युक्ते द्वैतज्ञानं तस्य नश्यति इत्यर्थः। अस्य विवरणम् अग्रिमकक्षायां कुर्मः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। सन्देहाः सन्ति वा? आचार्य, एका शङ्का अस्ति। यदि मन्त्राः मानसिकाः एव इति चेत् मनोवृत्तिरूपाः मनोवृत्तिरूपाः इति चेत् अष्टाध्याय्यां यत्किमपि उच्चैरुदात्तः नीचैरनुदात्तः इत्यत्र स्वराणाम् उच्चारणम् एव उक्तं खलु? तत्र मनोवृत्तिरूपः कथं भवितुं शक्यते? तदेव उच्यते। आदौ तेषां स्वरूपं किं भवति इति चेत् मनोवृत्तिरूपमेव भवति। किन्तु मनोवृत्तिरूपाणां तेषाम् अभिव्यक्तिः शब्देन क्रियते। यतः यज्जानाति एवं खलु, नाम तादृश ताल्वादिस्थाने अभिहतः शब्दः तद् अभिव्यञ्जयति। एतावता शब्द एव मन्त्रः इति न इत्यर्थः। तेषां मनोरूपत्वमेव वर्तते, मनोमयत्वं नाम मनोवृत्तिरूपत्वमेव वर्तते। मनोवृत्तिं विना केवलशब्दाः यथा इदानीं विकल्पवृत्तयः अपि भवन्ति। यथा इदानीम् अर्थरहितं किञ्चित् उच्यते, किन्तु तेषां यद्यपि मनोवृत्तित्वम् अस्ति किन्तु अर्थेन साकं तेषां सम्बन्धः नास्ति, तदेव विकल्पवृत्तिरित्युच्यते। एतेषां तु तथा नास्ति, अर्थोऽपि वर्तते। अतः शब्दरूपत्वम् एव न, अपि तु मनोवृत्तिरूपत्वं तेषाम्। अत एव मानसः जपः विहितः अस्ति। तत्र श्रुतौ मानसः जपः विहितः एतेनैव ज्ञायते वेदस्य वस्तुतः मनोवृत्त्यात्मकत्वं। तादृशमनोवृत्तीनां मन्त्ररूपाणाम् अभिव्यक्तिः शब्दादिभिः क्रियते। नाम एवं रूपेण नाद इत्यादि प्रयत्न इत्यादिभिः निष्पन्नशब्दैः अभिव्यज्यते। अभिव्यक्तिः तत् तावदेव, तदेव मन्त्रः इति न। तत् इति चेत् स्वरित उदात्तादि
स्वराणाम् उच्चारणं बाह्ये एव कर्तुं शक्यते खलु मनसि न शक्यते। स्वराणाम् एतत् उच्चारणम् इति वा? किन्तु जपः यदा जपेपि तत् सम्भवति वा द्रष्टव्यम्। अहं किञ्चित् मम गुरून् पृष्ट्वा वदामि। अस्तु आचार्य, धन्यवादः। धन्यवादः। समापयामि। धन्यवादः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते